अद्य नमो नमः। मम नाम विश्वासः। इदानीन्तन चलच्चित्रप्रसारणस्य विषयः गुरुपूर्णिमा उपविषयः अपि वर्तते। अद्य एषः मम कार्यालयः। अद्य अत्र कोऽपि नास्ति, अहम् एकाकी एव अस्मि। किमर्थम् अद्य जुलै चतुर्थे दिने अमेरिकीयाः स्वदेशस्य ब्रिटिश् जनेभ्यः स्वातन्त्र्यं स्मरन्ति। एतत् तेषां स्वातन्त्र्यदिनाचरणं यथा तेभ्यः यथा हि तेभ्यः एषा पुण्यतिथिः अस्ति, अस्मभ्यम् अपि ह्यः वा परह्यः पौर्णमास्यां शुभतिथौ गुरुपूर्णिमा इति शुभतिथिः आचर्यते स्म। तदा गुरवः स्मर्यन्ते। अहम् इदानीं संस्कृतगुरून् स्मर्तुम् इच्छामि। एवं सति तेषां विषये वक्तव्यं चेत् किञ्चित् व्याकरणविषये वक्तव्यं भवति। तदर्थम् इदानीं ये अपि मम वार्ता शृण्वन्ति ते सर्वे संस्कृतभाषिणः सन्ति, अतः ते जानन्ति वाक्याः सन्ति। यद् अहं वदामि वाक्याः सन्ति, तत्र पदानि सन्ति। व्याकरणदृष्ट्यापि जानीयुः। व्याकरणदृष्ट्या महर्षिणा पाणिनिना उक्तं सुप्तिङन्तं पदम् इति। संस्कृते प्रत्येकं पदं गृह्णातु, किमपि पदं गृह्णातु, तत्र अन्ते सुप्रत्ययः वर्तते उत तिङ्प्रत्ययः वर्तते। इत्युक्ते उदाहरणाय भवन्तः जानन्ति एव, रामः कृष्णः, रामेण कृष्णेन कृष्णाय कृष्णस्य, एते सर्वे सुबन्ताः इति, अन्ते सुप्रत्ययः अस्ति। अस्य, अह, एण इत्येतत् सर्वं सुप्रत्ययः। तथैव तिङन्तम् इति भवति। तिङन्तः इत्युक्ते भवति, गच्छति, चलति, अगच्छत्, गतवान्, गमिष्यति इत्येतादृशाः सर्वा तिङन्तः। अन्ते यत् ति, मि, अन् इत्येतत् सर्वम् अस्ति खलु, तत्सर्वं तिङ्प्रत्ययः इति, ते सर्वे तिङ्प्रत्ययः इति। इदानीं सुबन्ताणां विषये, सुबन्ताणां मूलपदं प्रातिपदिकम् इति उच्यते। प्रातिपदिकं प्लस् प्रातिपदिकस्य सुप्रत्ययेन सह योगेन सुबन्तः जनयन्ति खलु। इदानीं प्रातिपदिकानां विषये किं वक्तव्यं? प्रातिपदिकानां विषये मह्यम् एतत् वक्तव्यमासीत्। पाणिनिना महर्षिणा उक्तमासीत् अर्थवदधातुरप्रत्यय प्रातिपदिकम् इति, अर्थवदधातुरप्रत्ययं प्रातिपदिकम् इति। यत् किञ्चित् वर्णदोषः वर्तते तत्र अहं जानामि, परन्तु अर्थः एषः, यत् शब्दम् अर्थवदत् अस्ति, धातुः नास्ति, प्रत्ययः नास्ति तस्मिन्, तत् प्रातिपदिकम् अस्ति। अतः अस्मात् बहवः मूलशब्दाः जन्मं प्राप्नुवन्ति। उदाहरणाय अंश इत्युक्ते अङ्ग इति अपरं प्रातिपदिकम्। एतत् सर्वं धातुः इत्युक्ते क्रियापदस्य मूलः। उदाहरणाय गम् इति धातुः, गच्छति इत्यत्र, भू इति धातुः, भवति इत्यत्र, तत्सर्वं नास्ति एतत्। एतत् अङ्ग तथा अम्बा तथा एतत् उक्तवान् खलु, एतत् प्रातिपदिकमस्ति। किमर्थं चेत् एतत् धातुः नास्ति, तथा धातुः नास्ति तत् विहाय एतत् एतस्मिन् प्रत्ययः अपि नास्ति। उदाहरणाय यदि अहम् अवदिश्यम् अङ्गस्य इति अवदिश्यं, तत् प्रातिपदिकं न भविष्यत्। किमर्थं चेत् अन्ते सुप्रत्ययः वर्तते, अतः अत्र प्रत्ययः नास्ति। तथा एतद् अर्थवदस्ति, अर्थहीनः नास्ति। अत्र अस्ति खलु
अङ्ग इत्युक्ते अर्थमस्ति. अङ्ग इत्युक्ते एतद् मम अङ्गम्, एतद् अपरम् अङ्गम्, एतद् अन्यम् अङ्गम्, एतानि सर्वाणि अङ्गानि एव. अतः अर्थः वर्तते, अर्थवदस्ति, धातुः नास्ति, अप्रत्ययः अस्ति, अतः प्रातिपदिकं. तथा इदानीं परं तु अपराः प्रातिपदिकानि सन्ति, तेषां गणनाय प्रातिपदिकगणे पाणिनिना महर्षिणा एवम् उक्तं, कृत्तद्धितसमासाश्च इति. इत्युक्ते अस्य सूत्रस्य अर्थः एषः, कृदन्ताः ये सन्ति, उदाहरणाय गतवान्, भवान्, चलन्, गच्छन् इत्येतत् सर्वम् अस्ति खलु, एते सर्वे कृदन्ताः, एते अपि प्रातिपदिकाः इति. कृत्तद्धितसमासाश्च इति, तद्धितान्ताः इति वर्तन्ते. उदाहरणाय वासुकेय, भार्गव, दाशरथि, एते सर्वे तद्धितान्ताः इति. तेपि प्रातिपदिकाः खलु, तेपि प्रातिपदिकाः. तथा कृत्तद्धितसमासाश्च, इदानीं समासानि समासाः एवं भवन्ति. सीतापतिः, सीतायाः पतिः, सीतापतिः, एतत् समस्तपदं सीतापतिः इति. सीतापति इत्येतत् प्रातिपदिकम् इति मन्यते व्याकरणे. किमर्थं चेत् तस्यापि सुप्रत्ययोगः साध्यं खलु. एवम् अनेन सूत्रेण ज्ञायते सुप्तद्धितसमासाश्च इति. अत्रापि दोषः स्यात्, अस्ति चेत् अवश्येन सूचयन्तु, अहम् अवश्येन लिखामि. आं, मम टिप्पणीषु तत् भवतु. अग्रे प्रातिपदिकविषये किमर्थं वदन् अस्मि अहम्? अत्र केनचित् गुरुणा मम भ्रमः दूरीकृतः, तद् स्मरन् अस्मि, तद्विषये वदन् अस्मि. कः भ्रमः आसीत्? इदानीम् अहम् उक्तवान् गतवान् इत्येतत् प्रातिपदिकं, किमर्थं चेत् सुप्तद्धित कृत्तद्धितसमासाश्च इति सूत्रात्. तथा अङ्ग, अम्बा इत्येतत् सर्वं प्रातिपदिकम् इत्युक्तवान्. तत् कस्मात् सूत्रात्? तत्र अहम् उक्तवान् खलु, अर्थवदधातुरप्रत्ययं प्रातिपदिकम् इति, तस्मात्. परं तु सेवकी इत्येतत् शब्दं स्वीकरोति चेत् तत् प्रातिपदिकम् अस्ति वा नास्ति? किमर्थं चेत् तत् अप्रत्ययः नास्ति, अतः प्रथमनियमात् एतत् प्रातिपदिकं भवितुं न अर्हति. तथा द्वितीयात् नियमात् अपि प्रातिपदिकं भवितुं न अर्हति, किमर्थं चेत् सेवकी इत्येतत् कृदन्तं नास्ति, तद्धितान्तं नास्ति, तथा समासान्तं नास्ति. यद्यपि अस्य पदस्य मूलस्तु मूले तु सेवा, सेव् इति धातुः वर्तते. सेवक इत्येतत् कृदन्तं, तत् प्रातिपदिकम् इति अङ्गीकुर्मः. परं तु तदनन्तरं कश्चन ङी गणस्य प्रत्ययः प्रत्ययेन सह योगेन तत् एतत् सेवकी शब्दं जायते. ण्यन्त इति उच्यते एतत्, सेवकी इत्येतत् ण्यन्त. ण्यन्तं प्रातिपदिकं नास्ति एतयोः नियमयोः. परं तु अत्र मम अवगमनमासीत्, ङ्यन्तपदाः प्रातिपदिकाः न सन्ति इति. परं तु एषः भ्रमः अस्ति इति निरूपितम् अभवत् स्वरूपवर्येण. एवं किम् उक्तम् इत्युक्ते, परिभाषाः सन्ति. पाणिनिना पूर्वम् अनेकाः वैयाकरणाः आसन्, तेषां परिभाषाः आसन्, ते पाणिनिनापि स्वीकृताः सन्ति.
तस्मिन् विषये पतञ्जलिना महाभाष्यम् अपि लिखितमस् वर्तते. श्रूयते एकशताधिकत्रयस्त्रिंशत् सङ्ख्यायाम् आसन् एते परिभाषा इति. तासु परिभाषासु अन्यतमा एका परिभाषा वर्तते. तत्र लिख्यते प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति. इत्युक्ते प्रातिपदिकम् इति यत्र संज्ञा इत्युक्ते वेरियबल् सिम्बल् किमपि वदतु, प्रातिपदिकम् इति नाम यदस्ति तद् यत्र यत्र उल्लेखः अस्ति तत्र न केवलं सु न केवलं अर्थवदधातोरप्रत्ययः इत्यस्मात् ये आगच्छन्ति ते सन्ति, न केवलं अन्याः ये कृदन्ताः तद्धितान्ताः च समासान्ताः सन्ति, तान् विहाय अपि एतत् सेवकी इत्येतत् लिङ्गविशिष्टानामपि ग्रहणं, तद् लिङ्गविशिष्टपदं तस्यापि ग्रहणं भवितव्यं, तदपि प्रातिपदिकम् इति अनया परिभाषया ज्ञायते. एतत्तु श्री स्वरूपवर्येण मह्यम् उक्तम्. स्वरूपवर्यः कक्षा चालयति, एषा दूरवाणीकक्षा अस्ति. पूर्वं जनार्दन हेग्गडे वर्यस्य कश्चन पुस्तकं वर्तते, उत्तमव्याकरणपुस्तकं पुस्तकं वर्तते, उत्तमं व्याकरणं पुस्तकं व्याकरणपुस्तकं क्षम्यतां. तस्य नाम इदानीं तु शुद्धिकौमुदी इति पुस्तकम् आधारीकृत्य पाठयन् अस्ति. तत्पूर्वं भाषापाकः, जनार्दन हेग्गडे वर्यस्य भाषापाकः इति पुस्तकं पाठितवान्, ते सर्वे पठितवन्तः. तद् अहं दूरवाण्यां डौन्लोड् कृत्वा आर् एस् एस् माध्यमेन डौन्लोड् कृत्वा शृण्वन् आसम्. सर्वान् न श्रुतवान्, केचन कानिचन एव श्रुतवान् मुद्रणान्. तथा शुद्धिकौमुदीकक्षायां प्रह्यः सोमवासरे एव, आं सोमवासरे अहं गतवान्. तदा प्रातिपदिकानां विषये एषा चर्चा जाता, तथा नियन्तानामपि विषये चर्चा जाता. अतः अहं पुनः एतस्मिन् विषये तेन सह सम्भाषणं कृतवान् आसम्. परन्तु एवं पृष्टवान् कथं अन्ते पत्रं लिखितवान् कथं सेवकी ये उदाहरणाय एते नियन्ताः आबन्ताश्च प्रातिपदिकानि न खलु भवता उक्ताभ्यां सूत्राभ्याम् इति उक्तवान्. सः अङ्गीकृतवान्. तदनन्तरम् एतत् परिभाषा अस्ति इति सूचितवान्. एवं तेन गुरुणा मम भ्रमः दूरीकृतः खलु. आम्, तद्विहाय अन्यं रुचिकरम् अस्ति वर्तते गुरूणां विषये न व्याकरणविषये, क्षम्यता. तत् ज्ञाप्प्रातिपदिकात् इति, ज्ञाप्प्रातिपदिकात् इति अधिकारसूत्रो वर्तते पाणिने अष्टाध्याय्यां. तत्र ज्ञाप्प्रातिपदिकात् इत्यत्र ङि प्लस् आप् प्लस् प्रातिपदिका इत्येतत् समासं कृत्वा ङ्यन्ताः आबन्ताः प्रातिपदिकाश्च समासं कृत्वा ङ्याप्प्रातिपदिकानि तेभ्यः ङ्याप्प्रातिपदिकात् इति भवति. समाहारद्वन्द्वसमासं कृत्वा ङ्याप्प्रातिपदिकात् इति आगच्छति. सूत्रस्य विवरणम् अहम् इदानीं दत्तवान्. यदि ङ्यन्ताश्च आबन्ताः प्रातिपदिके अन्तर्भूताः अभविष्यन् किमर्थं सः महर्षिः पाणिनिः एवं ज्ञाप्
प्रातिपदिकात् इति नियमम् असृजिष्यत् इति मम प्रश्नः जातः. अहं पृष्टवानपि, सः उक्तवान् एषः प्रसिद्धः प्रश्नः, पतञ्जलेः अपि कश्चन पृष्टवान् तद्विषये, पतञ्जलिः अपि स्पष्टता दत्तवान् अस्ति, तदेव मह्यमपि उत्तरितवान् तदाधारीकृत्य.